श्रीमद्वेदान्तदेशिकप्रार्थनाष्टकम्। श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। श्रीमल्लक्ष्मणयोगीन्द्रसिद्धान्तविजयध्वजं विश्वामित्रकुलोद्भूतं वरदार्यमहं भजे। त्रयीचूडागुरो स्वामीन् कृपाम्भोराशिना त्वया विज्ञापनं मामकीनं श्रोतव्यं श्रुतवत्सल। त्रयीचूडागुरो स्वामीन् कृपाम्भोराशिना त्वया विज्ञापनं मामकीनं श्रोतव्यं श्रुतवत्सल। त्रय्यन्तार्य भवत्पादपङ्केर्युषां सतां स्वयं मयि सदा भूयादनुग्रहपरम्परा। श्रीसंयमीन्द्रसिद्धान्तनिधिरक्षैकदीक्षित नियतं कुरु दासं मां सर्वतन्त्रस्वतन्त्र मे। ज्ञानभक्त्यादि तत्सम्पत् प्रदायिन्यानुकम्पया स्यादसाविति वीक्षस्य वेदान्ताचार्यवर्य मां। श्रीवेङ्कटेशघण्टात्मन् यतीन्द्रषटजित्प्रिय रहस्यत्रयसारोक्तनिष्ठां श्रेष्ठां प्रयच्छ मे। त्वत्कृतीष्वागमान्तार्य सम्यक्कृतपरिश्रमैः नित्ययोगो महाभागैः त्वदेकान्तिविरस्तु नः। कदाचित् क्वापि केनापि कवितार्किकसिंहमां श्रीकान्ततत्पराचार्येषु प्रसक्तागसं गुरो। श्रीमद्वेङ्कटनाथार्य त्वदीयचरणद्वयं भवद्भक्तवत्परत्रापि मदीयं शरणं सदा। साधनं व्याहरण्येतत् प्रत्यगं प्रार्थनाष्टकं वेदान्ताचार्यपादाब्ज भक्तिरत्नाकरो भवेत्। साधनं व्याहरण्येतत् प्रत्यगं प्रार्थनाष्टकं वेदान्ताचार्यपादाब्ज भक्तिरत्नाकरो भवेत्। जयति श्रुतिचूडार्य श्रीमान् अद्भुतचन्द्रमाः सकला यत्र हि कलाः निर्मला नित्यपुष्कलाः। जयति श्रुतिचूडार्यः श्रीमान् अद्भुतचन्द्रमाः सकला यत्र हि कलाः निर्मला नित्यपुष्कलाः। कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः।